स्थाई रेवजया भया अलिरारोग्य ईश्वरीय भिन्न श्री बेजा ब्रह्मण्ठाधीशानम् श्री विश्वेशतीर्थ श्री पदानं प्रेरणा कर्तुम् अगर्तुम् अन्यथा कर्तुम् समर्थस्य श्री भारतीय रमण कप्राणां दरगता श्री बेजा ब्रह्मण्ठाधीशानम् श्री विश्वेशतीर्थ श्री पदानं प्रेरणया कर्तुम् अकर्तुम् अन्यथा कर्तुं, कर्तुं समर्थस्य श्रीभारतीरमणमुख्यप्राणान्तर्गत श्रीमहाविष्णानुग्रहसिद्ध्यर्थं यथाशक्ति यथामति भगवद्भक्तैः साकं श्रीविश्वेशतीर्थश्रीपादैः स्वप्नसूचित श्रीविष्णुसहस्रनामस्तोत्रपारायणं नामत्रयं त्रिजपुंच वयं सर्वे कुर्मः मनोज्ञां देहि अस्य श्री विष्णु दिव्य सहस्रनाम स्तोत्र महांद्र भगवान वेदव्यासि अनुष्टुंद श्री विश्व श्री महाविष्णुदेवता श्री महाविष्णु प्रसाद सिद्धरते पारायणे विनोद भगवते वासुदेवाय विश्वाय नम ओं ॐ विश्वं विष्णुरवषत्कारो भूतभूयभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रघ्नोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंभव पुश्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानभूतादरमिथिरम्भवो भावनो भरता प्रभव प्रभुरीश्वरः स्वयंभूशम्पुरादित्यः पुष्कराक्षोमः अनादिनिधनो धाता विधाता धातुरुत्तमः अमीयोषिकेश पद्मनाभो मल प्रभु विश्वर्मा मन स्पष्टास्थ विष्ट विरोध्रुव अग्राह्य शाश्वत कृष्ण रोहिताक्ष ईशान प्राणद प्राणोदेष्ठ श्रेष्ठ हिरण्यकर भो, भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधृषः कृतज्ञः कृतिरात्मवान् सुरेशरणं शरमा विश्वरेताः प्रजा भवः अहसंवत्सरो व्याड् प्रत्ययः सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्ध सर्वाधिरच्युत ऋषा कपिरमी आत्मा सर्वयोग विनिस्कृत वसर्वसमना सत्य समात्मा संहित सम अमोद पुंडरी काक्षो अमृतशाश्वतस्थानरवरारोह महातपः सर्वविद्वानुरविश्वक्सेनो जनार्तनः वेदो वेदविदो लिङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षस्रुताध्यक्ष धर्मा धर्माध्यक्ष श्रुताकृतः चतुरात्मा चतुर्व्यूहश्चतुरंष्टश्चतुर्भुजः

महाबुद्धर महाबुद्धरमहावीर्यो महाशक्तरमहाद्युतिः अनिर्देशवपश्रीमाननीयात्मा महादृज महेश्वासोमही भरता श्रीनिवासः सदा गतिः विरुद्धः सदानन्दो गोविन्दो गोविदाम्पतिः मरीचरदमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्वतपाः पद्मनाभप्रजापतिः अमृत्यः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः अथोशास्ताविशतात्मा सुरार्यः गुरुर्गुरुतमो गुरु धामः सत्यः सत्यपराक्रमः निमिषो निमिष अग्रणी रामणी श्रीमान्यायो नेता समीरणः सहस्रमुर्धा विश्वात्मा सहस्राक्षःसहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्धनः अहः संवर्तको वह्निरणिरो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधकः नरनारायणो नरः असङ्ख्येयो ब्रह्मीयात्मा विशिष्टः शिष्टगच्छतिः सिद्धारतः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा परवा वृषभो वर धर्मो वर धर्मानाश्च रलिक्त श्रुति सागरः सुबुधो धृधरो वाक् इन्द्रो वसुतो वसुः नयकरोपो प्रहद्रो पक्षिपि विष्टः प्रकाशनः बोधस्ते दोतिध्र प्रकाशात्मा प्रतापनः तद्ध स्पष्टाक्षरो मन्त्रस्तन्तां सुरभास्करद्युतिः ृतांशोद्भवो भानः श्वष बिन्दुः सुरेश्वरः ओषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभूय भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगाधिकृत्युगावरसोऽकमायो महाशनः अदृश्यो व्यक्तूप्रजितो विशिष्ट शिष्टे श्रिखंडीन श्ट हुशो वृशा क्रोध क्रोधकृत्ता प्रदीप प्राण प्राणुजिष्ठान प्रमत्ता प्रतिष्ठ कंध स्कंधर रोध्र यो वर रो आयु वाहनह वासुदेवो कृद भानुरादि देव पुरंदरह अशोकस्तारणस्थरशूरशौर जनिश्वरह अनुकूल शतावरत पद्मी पद्मनि भेक्षणह पद्मना घोरविंदाक्ष पद्मगर भ शरीरकृत महरतीर्थो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमस्समयज्ञोहवरहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवां समिति दयः ऋक्षरोहितो मार्गो वेतुर् मोदरः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभणो देवश्रीगर परमेश्वर करण कारण करता विकर्ता गहनो गुह व्यवसाय व्यवस्थान संस्थान स्थान दो स्थ। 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 रामो विरामो वीरतो मार्गो नियो नयो नयः वीरशक्तिमता श्रेष्ठो धर्मो धर्म विदुत्तम वैकुंठ पुरुष प्राण प्राणद प्रणव पृथु हिण्यगर्भ शत्रुघ्नो व्याप्त वायुरधोक्ष ऋतु सुदर्शन काल दक्षो विश्रामो विश्वदक्षिणः स्तारस्तावरस्तान प्रमाणं अर्थो नर्थो महाकोशो महाभोगो महाधनः अनरविण्णस्तविष्ठो भूधरमयूपो महामघः

मनोहरोदितक्रोधो वीरवहुरविदरणस्वशो व्यापीनैकात्मा नैकर्म कृतवत्सरोधनीश्वरः धर्मकृद्धर्मकृक्षरमक्षरम् अभिज्ञातसहस्रां शरविधा कृतलक्षणः जबस्तिने मिसत्वस्तस्सिम्हो भूता महिषरहा आरीदेवो महादेवो देवेशो देवभृतगुरुहो उत्तरो बो पतरकोप ताग्राना दंया पुरा कपिन्द्रो भूरी दक्षिनहा सोअमा पोम्रता पस्सो मापुरुते विनयोजयः सत्यसंधो दार्हः देवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः भजोमहार्हस्वाभाव्योजितामित्रः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षः कपिलाचार्यः कृतज्ञो मेधिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दश्रुषेणः कनकाङ्गली गुह्यो गभीरोगह नो गुप्तश्चक्रगदाधरः वेदा स्वंगोदित कृष्ण दृढ संकरशणोचुतह वर्णो वर्णो दुक्ष पुक्षराक्षो महामनाः भगवान मलहनन्तीव नमाली हलायुध आदित्य ज्योतिना आदित्य सहष्णय सुधन्वा खण्ड परशुरदारुणो द्रविणः प्रदः दिवस्पृक् सर्वदृग्यासो वाचस्पतिरयो निजः त्रिसामासा वनः सा मनिर्वाणं भेषजं धिषक् संन्यासकृच्छ मशन्तो परायणम् शुभांग गोहित गोपतर्गोता वृष्भाक्षो वृष प्रियरती वृत्तात्मा संक्षेपता क्षेमकृिव श्रीवत्स वत्सवास श्रीपतिश्रीमतांबर श्रीश श्री रश्री शश्री निवास श्री निधि श्री विभावना हा श्री धर श्री कर श्री यश्रीमान लोकत्रया श्रया हा सक्षसंगसता आनंदो आनंदरजोदर गणेश्वर हा विजितात्मा विधेयत्मा सत्कीर्तिसज्ञा उदीर्णः सर्वतश्चक्षरनीशतः स्थिरः भूषयो भूषणो भूतर्विशोकः शोकनाशनः अर्चश्मनरचितः कुम्भोऽविशुद्धात्मा विशोधनः अनिरुद्धोः प्रतिरतः प्रत्युम्नो मितविक्रमः कालनीमिनिहावीरः शौरिशूरिजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा के हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देशवपुरविष्णुरवीरोऽनन्तो धनन्दयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्मविवरधनः ब्रह्मविब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेज महोरगः महाक्रतुरमहायज महायज्ञो महाहविः स्तौस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसु मनाहविः सद्गतिः सत्कृतः सत्तासद्भूतः सत्परायणः शूरसेनो यजुश्रेष्ठः सन्निवासः सुयामुनः पूता वासो वासुदेवः सर्वासुनिलयो नलः दर्प दर्पो दृप्तरो तो विश्वमूर्तर महामूर्तर दीप्तमूर्तिरमूर्तिमा अनेक मूर्तिर व्यक्त शतमूर्तिशतानीकुत्तम श्यता लोकबंधुकनाथो माधव भक्तवत्सल सुवर्णवर्ण हेमावरांगंदरांगदी ीरः विषमः शून्यो घृताशीरचलश्चोकस्वामी त्रिलोकतृक् सुमेधा मेधतो धन्यः सत्यमेधा धराधरः तेजो वृषोदितिधरः सर्वशस्त्रकृतां प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुश्चतुर्योहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविरेकपात् समावर्तो निवृत्तात्मा दुर्दयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गस्तुस्तं तु वरधनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नाभोचनः अरको वाचसन श्रृङ्गी जयन्तः महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः परजन्यः पावनो निरः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुरभः सुरतसिद्ध शत्रुधिःशत्रुतापनः सप्तदिहनः अमूर्तिरनघोचिन्त्यो भयकृभयनाशनः कृशस्थूलो गृणब्रह्मणो महान् अधृतस्वधृतस्वास्य प्राग् वंशवरधनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामस्तु पर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयिता तमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः ीतिवर्धनः विहाय सगतरजोतस्विभुः रविरविरोचनः सूर्यः सवितारविरोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकदो अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः सनात्सनातनतपिरक्तपिरव्ययः स्वस्ति तस्वस् स्वस्ति भुक्स्वस्ति दक्षिणः कुण्डली छत्री विक्रम्यूर्तितशासनः शब्दादिगः शब्दसह शिशिरः शरवरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिणां विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीरः रक्षणः सन्तो जीवनः परि अवस्थितः अनन्तरूपोऽन्तश्रीर्जुतमन्युरभयापहः चतुरश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनातरभूर्भुवो लक्ष्मी सुवीरोरुचिराङ्गरः जननोदन जन्मादर भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः स प्रजागरः ऊर्ध्वः प्राणदःपणवःपणः प्रमाणं तत्त त्मा तन्मृत्युचरादिकः भूर्भुवः सस्तरुस्तारसहिता प्रपितामहः यज्ञो यज्ञपत्र यज्ञाङ्गो यज्ञवानः यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञयज्ञभुक्त्यज्ञसाधनः यज्ञान्तकृत्यज्ञगोह्यमनान्नादैव च आत्मयो स्वयं दातो वै खानः सा मगायनः देवकीनन्दनस्रष्टाशुतीश पापनाशनः शङ्कभिन्नन्दकीचक्रीशाङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाले गधीषाङ्गी शङ्कीचक्रीचनन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाले गधीषाङ्गी शङ्कीचक्रीचनन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमयिति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ॐ नम इति अच्युतानन्दगोविन्दनामोद्धारणभेषा नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम् अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 अच्युताय नमः गो अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः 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 अनन्ताय नमः गोविन्दाय नमः च्युतानन्दगोविन्दस्मृतिमात्रार्थिनाशनात् रोगान्मेनाशया शेषानाशुधि हरे श्रीरामदय रामदय दय राम राम श्रीरामदय राम दय राम राम श्रीरामदय रामदय दय राम राम श्रीरामदय रामदय दय राम राम श्रीरामदय रामदय दय राम राम श्रीरामय राम दय राम राम श्रीरामय राम जय जय राम राम श्रीराम दय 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 राम दय जय राम राम रामदय रामदयदय राम राम श्रीरामदय रामदयदय राम राम श्रीरामदय रामदयतय राम राम श्रीरामदय राम दय राम राम श्रीरामदय रामदयदय राम राम गुरुवारदेवारिनिकाय कालं संसारसिंहोरपरञ्चकूलम् कृष्णा प्रदत्तक्षयसिधुकूलं भवार्णमस्योत्तरणानुकूलं तमालनीलं धृत हेममालं विश्वस्य मूलं विविधोरुकपालं भक्तालपालं प्रणमामिबालं कुलूखलं धामवरेण भत्वाकर्षं भवान् भूमित् बिभद्यपाशे च कलम् खलं हरे विभिन्द्य विद्या त्वयमद्य सद्यः अपारे क्षीरोधे पृथुमतनसंसादितसुधा हर नैवा गृह्णात् सुरसुहितान् किञ्च सुलवाम् पायं पा पायम् पायम् रुचिरनवनीतञ्च समदन् प्रपेदेनोत्तृप्तिम् बत भगवतः पश्यत कृपाम् नमामि कृष्णं प्रविलुप्ततृष्णं स्मरामि बालं मनसा सदालं भजामि देवं दुरितो गदामं दयाभिरामं दयितं निकामं पञ्चमे स्वीयपरयाय कृष्णसेवा महोत्सवे नारचितं पद्यपञ्चकम् पद्यपञ्चकं तपःस्वाध्याय शुश्रूषा कृष्णपूजातं मुनिम् विश्वेशमिष्टसं वन्दे परराट् चक्रवरतिनम् श्रीकृष्णार्पणमस्तु